भगवान शिव के अनेक नामों में से एक नाम है गंगाधर। ये नाम कैसे आया, इसके बारे में एक रोचक कथा सुनते हैं संस्कृत में। कथा गंगावतरणम्। राजा भगीरथ गंगां पृथिव्याम् आनेतुं कठोरं तपः करोति। तस्य तपसा ब्रह्मदेवः प्रसन्नः भवति। ब्रह्मदेव गंगां पृथिव्यां प्रेषयितुम् अङ्गीकरोति, किन्तु गंगायाः वेगः अतीव प्रचण्डः। पृथ्वी तं सोढुं न शक्नोति। ब्रह्मदेव भगीरथं वदति, केवलं शिवः एव गंगायाः वेगं धारयितुं समर्थः, अतः शिवाराधना करोतु इति। तदा भगीरथः भगवन्तं शिवं प्रार्थयति। भगवान् शिवः प्रसन्नः भवति। अहं गंगां जटासु धारयामि इति वदति। यदा गंगा महावेगेन स्वर्गात् पतति, तदा शिवः तां स्वजटासु धारयति। गंगा शान्ता भवति। ततः परं शिवः स्वजटातः गंगायाः एकं मृदुप्रवाहं हिमालयमार्गेण पृथ्वीं प्रति मुञ्चयति। पृथ्वी सस्यशालिनी भवति। सर्वे जनाः आनन्दिताः भवन्ति। शिवः गंगाधर इति नाम्ना प्रसिद्धः भवति। धन्यवादाः।